नमो नमः। मम नाम विक्रम वाद्यकरः। अहं शोधार्थी अस्मि। दिल्लीविश्वविद्यालयस्य संस्कृतविभागे शोधकार्यं मम इदानीं प्रचलति। मम शोधविषयः भवति कामसूत्रकी वात्सायन सूत्रवृत्ति प्रौढप्रिया का समीक्षात्मक अध्ययन इति। अद्य कामसूत्रपूर्ववर्तिनी कामशास्त्रीय परम्परा इति विषये स्वल्पतया चर्चा मया करिष्यते। भारतीय संस्कृतौ पुरुषार्थचतुष्टयं स्वीकृतं। तत्र पुरुषार्थं चत्वारि पुरुषार्थाः भवन्ति: धर्म अर्थ काम मोक्षश्च। तत्र काम अन्यतमः पुरुषार्थः अस्ति। अस्माकं संस्कृतौ कामो न कदापि निन्दितो न च वर्जितः अस्ति। महाभारते उच्यते धर्मार्थ काम सममेव सेव्या न यो हि एकशक्तो स नरो जघन्य। अर्थात धर्मार्थ कामानां समानतया सेवनं कर्तव्यं। यदि कोऽपि जनः एकं प्रति अत्यासक्तो भवति तर्हि सः नरः जघन्य निकृष्ट अधम वा इति। अर्थात कामसेवनशास्त्रे निषेधः नास्ति। भगवान् श्रीकृष्ण गीतायाम् उवाच धर्माविरुद्धभूतेषु कामस्मि भरतर्षभ इति। अर्थात धर्मयुक्त काम भगवान् श्रीकृष्ण अस्ति, किञ्च स धर्मयुक्त काम रूपेण सर्वे समस्तेषु प्राणेषु विद्यमान अस्ति। अतः अयं धर्मयुक्तो कामः धर्माविरुद्धो कामः इति उक्तमस्ति गीतायाम्। अस्य तात्पर्यं किञ्चित् ज्ञातव्यं। धर्मयुक्त काम नाम तत्र धर्मयुक्त काम एव पुरुषार्थरूपः। यदि काम धर्मयुक्त न भवति तर्हि काम रिपुस्वरूपः भवति। धर्मयुक्त कामः पुरुषार्थस्वरूपः, धर्मवियुक्त कामः रिपुस्वरूपः इति। काम पुरुषार्थस्य प्रामाणिकग्रन्थः भवति कामसूत्रं। यथा धर्मशास्त्रस्य कृते मनुस्मृति इत्यादीनि शास्त्राणि सन्ति, तथैव काम इति पुरुषार्थस्य कृते कामसूत्रं महर्षि वात्स्यायनप्रणीतं कामसूत्रम् अस्ति। कामसूत्रात् अनन्तरं तत्र बहवः ग्रन्थाः विरचिताः आसन्, परन्तु किञ्च तेषां ग्रन्थानां नामानि अपि अस्माकं कर्णविवरम् आगच्छन्ति। तत्र ते ग्रन्थाः एवम् अस्ति। तत्र रतिरहस्यं, किञ्च रतिरहस्यं, अनङ्गरङ्ग, पञ्चसायक, सौम्यमातृका, कुट्टनिमतं, रतिमञ्जरी इत्यादयः ग्रन्थाः सन्ति। परन्तु कामसूत्रात् पूर्वं ग्रन्थशास्त्रीय परम्परा आसीत् न वा, कामशास्त्रीय परम्परा आसीत् न वा इति अस्माकं दृष्टिः तत्र न गच्छति। परन्तु तत्तु गन्तव्यमेव, तत्तु ज्ञातव्यमेव। महर्षिणा वात्सायनेन कामसूत्रे सा परम्परा उल्लेखिता वर्तते। सा परम्परा एवम् अस्ति यत् प्रजापतिब्रह्मा प्रजाः सृष्ट्वा तेषां प्रतिपालनं कथं भवेत् तदर्थं त्रिवर्गात्मकम् एकं शास्त्रं प्रणीतवान्। तस्मिन् शास्त्रे शतसहस्राणि अध्यायाः आसन्। अनन्तरं तस्मात् शास्त्रात् धर्मभागं नीत्वा भगवान् मनुः धर्मशास्त्रं प्रणीतवान्। तेनैव क्रमेण आचार्य बृहस्पतिः अर्थभागं नीत्वा अर्थशास्त्रं प्रणीतवान्। अनन्तरं महादेवस्य अनुचरः आचार्य नन्दी कामभागं नीत्वा कामशास्त्रं प्रवाच। नन्दीकृतकामशास्त्रे 10,000 अध्यायाः आसन्। नन्दीकामशास्त्रस्य आद्याचार्य विशुद्धाचार्य इति वक्तुं शक्यते। आचार्य यशोधरोऽपि तत्र तस्य जयमङ्गलटीकायाम् एकम् आख्यानम् उपस्थापितं। तेन अयं प्रमाणितं भवति यत्
नन्दी कामशास्त्रस्य आचार्यः अस्ति। तदाख्यानम् एवं प्रकारेण अस्ति यत् महादेवः उमाया सह दिव्यवर्षसहस्रं षोडशलोकम् अनुभूतवान्। तदानीं समये उमा महादेवयोः वासगृहस्य द्वारदेशे स्थितः नन्दी कामसूत्रं प्रवाच इति इदम् आख्यानं वर्तते। अस्य अभिप्रायः भवति नन्दी अपि कामशास्त्रस्य आचार्यः। नन्दीप्रणीतं कामसूत्रं कृतं, तत्र 10 सहस्राणि अध्यायाः आसन्। अनन्तरं श्वेतकेतुः तत्र 500 अध्यायैः नन्दीकृतं कामसूत्रं संक्षिप्तवान्। अर्थात् श्वेतकेतु कृतं कामशास्त्रं यदस्ति तत्र 500 अध्यायाः आसन्। अनन्तरं तत्र वाव्रव्य ऋषिः, पाञ्चालदेशीय वाव्रव्य ऋषिः आविर्बभूवः। सः अपि किञ्चित् संक्षेपं कृतवान्। वाव्रव्य ऋषि कृते कामशास्त्रे तत्र 50-100 अध्यायाः आसन्, किञ्च तत्र 7 अधिकरणानि अपि वर्तन्ते स्म। तानि अधिकरणानि भवन्ति साधारण अधिकरणं, सांप्रयोगिक अधिकरणं, साधारण अधिकरणं, सांप्रयोगिक अधिकरणं, कर्ण संप्रयुक्तकम् अधिकरणं, भर्याधिकरणं, पारदारिकं, वैषयिकं, पुनः औपनिषदिकम् इति। अनन्तरं दत्तकाचार्यः आविर्भूतः। दत्तकाचार्यः पाटलिपुत्रनगराणां वेश्यानां तत्र अनुरोधेन वैषयिकभागं पृथक् रूपेण तस्य सम्पादनं, तस्य विस्तारं कृतवान्। एवं रूपेण अन्ये 6 आचार्याः अपि अन्यानि 6 अधिकरणानि नीत्वा पृथक् शास्त्रं प्रणीतवान्। तेषु यथा सुवर्णनावः संप्रयोगिकं, तत्र कुच्चुमारः औपनिषदिकम् अधिकरणम्, एवं रूपेण नीत्वा तत्र पृथक् रूपेण तत्र सम्पादनं कृतवन्तः। तर्हि दत्तकादपि प्रणीतानां ग्रन्थानाम् एकदेशत्वं दृश्यते। अपरस्मिन् पक्षे तत्र पाञ्चालदेशीय वाव्रव्य ऋषि यत् कामशास्त्रं प्रणीतवान् तत् शास्त्रं भवति विशालाकारत्वात् अतः महर्षि वात्सायनः किञ्चित् सर्वम् अर्थं, कामशास्त्रस्य सर्वम् अर्थं संगृह्य संक्षेपेण सरलेन पुनः एकं कामशास्त्रस्य सम्पादनं कृतवान्। तत् शास्त्रमस्ति कामसूत्रम्। इदानीं वात्सायनप्रणीते कामसूत्रे 7 अधिकरणानि वर्तन्ते, परन्तु तत्र 36 अध्यायाः सन्ति। 64 प्रकरणानि अपि वर्तन्ते, परन्तु 36 अध्यायाः वर्तन्ते इति। अयं ग्रन्थः इदानीं बहु सरलः वर्तते। एकजनः तत्र स्वल्पेषु दिवसेषु सम्पूर्णं ग्रन्थं पठितुं शक्यते। अतः अयं ग्रन्थस्य तत्र महत्त्वं वर्तते। अयं ग्रन्थः महर्षिणा वात्सायनेन ब्रह्मचर्यपालनपूर्वकं लिखितः। अस्य प्रमाणमपि तत्र कामसूत्रे प्राप्यते। महर्षि कथयति यत् अन्तिमे कथयति तदेतद् ब्रह्मचर्येण
परेण च समाधिना विहितं लोकयात्रार्थं रागार्थस्य न संविदे इति। अर्थात् ब्रह्मचर्यपालनपूर्वकं तेन अयं ग्रन्थः लिखितः। इयमस्ति कामशास्त्रे परम्परा, वात्स्यायन पूर्ववर्तिनी कामशास्त्रे परम्परा। परन्तु एतदपि ज्ञातव्यम् अस्ति यत् या परम्परा वात्स्यायनेन उल्लेखिता तस्य ग्रन्थः प्रायः न उपलभ्यते। परन्तु केचन अन्यग्रन्थाः सन्ति, तस्य ते ग्रन्थाः कामसूत्रात् पूर्वं विरचिताः आसन्। तस्य अन्यतमं भवति पौरुरवमनसिजसूत्रम्। पौरुरवमनसिजसूत्रं ग्रन्थं कामसूत्रात् पूर्वं लिखितमस्ति। अस्य ग्रन्थस्य प्रणेता राजर्षि पुरुरवा। राजर्षि पुरुरवा भवति ऋग्वेदकालीनः एकः ऋषि। यथा पुरुरवा उर्वशी तत्र पुरुरवा उर्वशी संवादसूक्त ऋग्वेदकालीनः अस्ति पुरुरवा। किञ्च अस्मिन् ग्रन्थे तत्र केचन शब्दाः बहु पुरातन वर्तते। तस्मात् एवं मन्यते यत् अयं ग्रन्थः राजर्षि पुरुरवा कृतः अस्ति। अतः अयं ग्रन्थः पुरातनं वर्तते। अयं ग्रन्थः इदानीं समुपलभ्यते, प्राप्यते। अनन्तरं भवति कादम्बरी शीकरणसूत्रम् इति ग्रन्थः। अयं ग्रन्थोऽपि पुरुरवा प्रणीतमस्ति। अयं ग्रन्थोऽपि समुपलभ्यते। पुनः अपरग्रन्थद्वयं वर्तते। एकं भवति कामतन्त्रम्, आचार्यकर्णिसूतमूलदेव प्रणीतम् इदं पुस्तकमस्ति। अयं पुस्तकम् इदानीं न उपलभ्यते। अनन्तरम् एकं पुस्तकमस्ति, एकः ग्रन्थः अस्ति, आचार्य मूलदेव प्रणीतः, आचार्य मूलदेव प्रणीतं स्मरशास्त्रमपि इदानीं न उपलभ्यते। एतद्विहाय केचन ग्रन्थाः अपरे सन्ति। बाब्रव्यकारिका नाम्ना एकः ग्रन्थः अपि समुपलभ्यते। परन्तु बाब्रव्यकारिका यथा वाव्यऋषि पाञ्चलदेशीय वाव्यऋषि 500 अध्यायविशिष्टं कामसूत्रं प्रणीतवान्, यत्तु वात्स्यायनेन कामसूत्रपरम्परायाम् उल्लेखितं, तादृशग्रन्थः नास्ति। लघुकायग्रन्थः अस्ति। कदाचित् कामसूत्रे ये श्लोकाः वर्तन्ते तेषामेव श्लोकानाम् अनुवृत्तिः तत्र दृश्यते इति। अयं ग्रन्थः आदौ वाव्यऋषि प्रणीतम् अस्ति न वा, तस्मिन् विषये सन्देहः वर्तते। पुनः एकः अपरः ग्रन्थः अस्ति, कादम्बरी शीकरणसूत्रकारिका। अयं ग्रन्थः राजर्षि भरतेन प्रणीतम् अस्ति। राजर्षि भरतः तत्र केचन कामशास्त्रस्य शोधार्थिनः एवं चिन्तयन्ति यत् अयं ग्रन्थः भवति अयं ग्रन्थः भवति कामसूत्रात् पूर्वं विरचितः एकः ग्रन्थः। केचन एवं शोधार्थिनः कथयन्ति। परन्तु तेषाम् इदं मतं न समीचीनं वर्तते। यतोहि कादम्बरी शीकरणसूत्रकारिकायामेव एकः श्लोकः वर्तते। तत्र उच्यते यत् अयं ग्रन्थः मदिरापानविषयकग्रन्थः अस्ति। तर्हि वात्स्यायनः अयं विषयः न आलोचितवान्। अतः तस्य पूरणार्थम् अहं भारतः इमं ग्रन्थं लिखामि इति तेन उच्यते तस्मिन् ग्रन्थौ। तर्हि अयं ग्रन्थः कदापि कामसूत्रात् पूर्वं विरचितः ग्रन्थः भवितुं नार्हति। इत्युक्ते तत्र
षट् षड्नां ग्रन्थानां नामानि मया उल्लिखितानि, परन्तु तत्र चत्वारि ग्रन्थाः तत्र कामसूत्रात् पूर्वं विरचिताः सन्ति इति तु निश्चयेन वक्तुं शक्यते, परन्तु एते द्वौ ग्रन्थौ एतौ द्वौ ग्रन्थौ कामसूत्रात् पूर्वं विरचितौ न वा इति विषये संशयः वर्तते। एकं तु एका वाव्यव्यकारिका अपरस्तु कादम्बरी श्रीकरणसूत्रकारिका इति। इयमस्ति कामशास्त्रीयपरम्परा, वात्स्यायन पूर्ववर्तिनी कामशास्त्रीयपरम्परा। नमो नमः, धन्यवादः।